नमस्ते नमस्ते। परोपकाराय फलन्ति वृक्षाः परोपकाराय फलन्ति वृक्षाः परोपकाराय वहन्ति नद्यः परोपकाराय वहन्ति नद्यः परोपकाराय दुहन्ति गावः परोपकाराय दुहन्ति गावः परोपकाराय सदा विबुदयः परोपकाराय सदा विबुदयः परोपकाराय फलन्ति वृक्षाः परोपकाराय वहन्ति नद्यः परोपकाराय दुहन्ति गावः परोपकाराय सदा विबुदयः परोपकाराय फलन्ति वृक्षाः परोपकाराय वहन्ति नद्यः परोपकाराय दुहन्ति गावः परोपकाराय सदा विबुदयः।